नमस्काराः। पाणिनी अष्टाध्याय्यां प्रथम अध्यायस्य प्रथमपादस्य सूत्रमिदं वर्तते वृद्धिरादैच् इति। अस्य सूत्रस्य अर्थः आदैच् वृद्धिसंज्ञः स्यात्, अर्थात् आच्च ऐच्च इति आदैच् समाहार द्वन्द्वसमासः, वृद्धि इति पृथक् पदम्। वृद्धि इति संज्ञा, आदैच् इति संज्ञी। सामान्यतः लोके वयं सर्वे जानीमः, संज्ञा भवति तस्य प्रयोगः आदौ न भवति। प्रथमं संज्ञी अनन्तरं संज्ञा। यथा कश्चन मांसपिण्डः वर्तते देवदत्तः, तर्हि देवदत्तस्य नामकरणं तु मांसपिण्ड आगमनानन्तरमेव जातम्।